द्वाविंशदशकं दशकं 22 कृष्णकथा। श्रियः पतिर्गोमलमूत्रगन्धिनी हस्तप्रभो गोपकुले विषण्णः कृष्णाभिदो वत्सबकाधिभीतो रुदन् सदा देवि निनाय बाल्यम्। हैयङ्गवीणं मथितं पयश्च गोपीर्विलज्ज सततं ययाचे स चाम्बया घोरसचौर्यचुञ्चुः उलूखले पाशवरेण बद्धः। वनेषु भीमा तपशुष्कगात्रो गाश्चारयन् कण्टकविद्धपादः वन्याभुपायि फलमूलभक्षी दिने दिने ग्लानिमवाप कृष्णः। दैवेन मुक्तः स च गोपदास्यात् अक्रूरनीतो मथुरां प्रविष्टः कंसं निहत्यापि हताभिलाषः तत्रोग्रसेनस्य बभूव दासः। दृष्ट्वा जरासन्धचमूं भयेन स बन्धुमित्रो मथुरां विहाय धावन् कथञ्चित् बहुदुर्गमातः स द्वारकाद्वीपपुरं विवेश। स रुक्मिणीं जाम्बवतीं च भामां कन्यास्तथा द्व्यष्टसहस्रमन्याः समुद्वहन् सस्मितनर्मलापः क्रीडा मृगो भूत् सततं वधूनाम्। सदस्युवृत्तिस्त्रिदिवाज्जहार भामा नियुक्तसुरपारिजातम् सत्या च तं गोवृषवत्सरोषं भद्वा तरौ दुर्वचसाभ्यषिञ्चत्। श्रीनारदायातितये तया स दत्तोत मुक्तो मुनिना च नीतः ततस्तयास्मै कनकं प्रदाय पुनर्गृहीतस्त्रपयापमौनम्। सूतिगृहाद भीष्मकजासुते स प्रद्युम्ननाम्नीश्वरि शम्भरेण हृते शिशौ निर्मथिताभिमान उच्चैरुदं स्वां शरणं प्रपन्नः। पुत्रार्थिनीं जाम्बवतीमपुत्रां सतोषयिष्यन्नुपमन्युशिष्यः मुण्डी च दण्डी च शिवस्य शैले मन्त्रं जपन् घोरतपश्चकार। वरेण भर्गस्य दशात्मजान् सा प्रासूत सर्वा दैताशौरेः तथैव लब्ध्वा स सुतायुतानि सुखं न लेभे निजकर्मदोषात्। शापादृशीनां धृतराष्ट्रपत्न्याः चान्योन्यवैरेण कृताः हवेषु सर्वे हता हन्तकुलं यदूनां महत्प्रदग्धं वनमग्निनेव। व्याधेषु विद्धो मृतमापकृष्णः कुशस्थली चाब्धिजलाप्लुताभूत् आजह्रिरेद्यस्युभिरेण साष्टावक्रस्य शापेन यदुस्त्रियश्च। एवं हरिः कर्मफलान्यभुङ्क्त न कोऽपि मुच्येत च कर्मबन्धात् दुःखं त्वभक्तः स सुदुस्सहं स्यात् भक्तस्य ते तत्सुसहं भवे च। जानास्य हन्ते पदयोरभक्तो भक्तो नो किं वेति न चैव जाने त्वं सर्वशक्ता कुरु मां सुशक्तं सर्वत्र भूयोऽपि शिवे नमस्ते। ॐ श्री